अथ श्री गोविंदराज निर्वाण स्तुतिः। श्री गुरुभ्यो नमः। हरिः ओम। दक्षिण प्रवाहिनी भीमा यस्य स्मरणपथा स्मृता गोविंदपुरराजर्यो कामितार्थप्रदायकः। गोविन्दराजराजेन्द्रं गोविन्दम् अहं भजे गोविन्दछत्रयुक्तं च गोविन्दं प्रियं प्रभो। गोविदो गोपतिर्गोपः सर्वगो अभयप्रदः गोविदं गोगतिश्चैव गोमतिर्गोधरस्तथा। महाकालस्त्रिकालश्च कालज्ञः कालवर्जितः त्रिसत्यो द्वापरं त्रेता भवद्वारं त्रिविक्रमः। प्रणवेन चलक्लक्षो वैशरचाप गदाधरः गोग्रामनिवासी च उत्तुङ्गस्तथैव च। शेषशायी योगशायी क्षीरशायी महेशयः जगद्धात्री च वैगुण्य कारणं पृथिवीपति। मुद्रो भद्राः करश्चैव अखिलमुद्रा विवर्जितः चारुगात्रास्थितश्चैव शरीरश्च नियामकः। पञ्चस्थो पञ्चकृत्पञ्च पञ्चेन्द्रियनियन्त्रकः सुषुम्नश्च सुषुप्तिश्च ईडा पिङ्गलसंस्तुताः। अच्युतानन्द गोविन्द वचनं वाङ्मनियामकः त्रिलोकवासि त्रैलोक्यं सर्वदोषविनाशकं जागृतस्वप्नवस्थै च विहीनो वै प्रवर्तकः। विज्ञाने वैद्यरूपं च जीवो जीवेश वैस्तथा। गोविदं रूपभूतस्थो देवदानवसंस्थिताः भुवनाधिपतिश्चैव स्वधा स्वाहारतिस्तथा। ईशश्च गरलाध्यक्ष वैष्णवः अप्रमेय च पुष्करो पुष्कराध्यक्ष सर्वसर्वेश्वरैश्वरः। अश्वत्थो निम्बकः प्रोक्त भारतस्तरुपोषकः तेजकृत्तेजरूपस्य वसुधैव कुटुम्बकम्। नागास्तृप्यं सुपर्णाश्च स्तृप्यं मागस्त्यप्राशनः रक्षाटो भूतराजस्य विघ्नहर्ता स्वरोचितः। उत्तुङ्गपीठराजश्च प्रलयान्तकजगत्प्रभुः ब्रह्मादिस्तम्भपर्यन्तं सर्वभूतनियोजकः। जननमरणवृत्तेषु उद्वीजस्वेदजाण्डजाः जरायुजन्ममुक्तं च गोविदो मोक्षदायकः। आत्मवियोगपूर्वेषु वृन्दावनसमीपतः गोमये परिवृत्ये च तिलकशच्छादन एव च। उपरि श्वेतवस्त्राश्च शालिग्रामस्तु स्थापितः तस्य स्थाने निवृत्त्यं च जीवमुक्तिः सुनिश्चितः। विहङ्गग्रन्थाधारे सर्ववृत्तविनिस्मृतः गोविन्दराजसूक्तश्च दृष्ट्वा तु स्वप्नवस्थितः। इन्दिरेशस्तुतः प्रोक्त रचिता प्रणिपपूर्वकं साष्टाङ्गवन्दनं कृत्वा स्तुतिः सम्पन्नपूरणः। श्रीलक्ष्मी गोविन्दराजार्पणमस्तु।